पञ्चत्वारिवास्पदानि तं गुणत्रयातीतः तं वस्तात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारास्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनोच्छायन्ति नित्यं तं ब्रह्मा त्वं विष्णुत्वं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरम् धनादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारं परतरः अर्धेन्दुरुषितं तारेण वृत्तं धनकर्षिः एतद् छन्दः गणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं मस्तेर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णगुं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितं भक्तान् देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। गजानन भगवान् की जय। बृहस्पति प्रसूता स्थानो मुञ्चन्त ब्रह्मसः। इदं फलं मया देवा स्थापितं पुनस्तव तेन वेद सबलान् वाप्ते भवेत् जन्मनि जन्मनि। महागणाधिपतिदेवताभ्यो नमो नमः। फलोदकस्नानं समर्पयामि। हरिकेलफलोदकस्नानं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। बलं सन्निधि चलति। पुनः शुद्धोदकस्नानं समर्पयामि। सन्निधि बलं शुद्धोदकस्नानान्तरेण गन्धं गन्धद्वारान्तरादर्शां करीषिणी ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं दिव्यश्रीचन्दनं समर्पयामि। चन्दनान्तरेण आरिद्रिका सुगन्ध परिमल द्रव्याणि समर्पयामि। यागं पुष्पैः पूजयामि। दूर्वायुग्मेन पूजयामि। आयने ते परायणे दूर्वारोहन्तु पुष्पिनीः रथाच्च पुण्डरीकानि समुद्रस्य गृहाय मे सर्वाभरणार्थे गन्धाक्षता पुष्पाणि समर्पयामि। महागणाधिपतिदेवताभ्यो नमो नमः। विघ्नराजाय नमः। धूम्रकेतवे नमः। गणाध्यक्षाय नमः। बालचन्द्राय नमः। गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। हेरम्बाय नमः। स्कन्दपूर्वाग्रजाय नमः। महागणाधिपतिदेवताभ्यो नमः। गणाधिपतये नमः। गम्भीराय नमः। गणेशाय नमः। गणवन्दिताय नमः। गणनीयाय नमः। कयोडिते नमः। नयशार्दूलप्रदायवाहनाय नमः। मुनिजनवन्दिताय नमः। शूर्पकर्णाय नमः। पार्वतीनन्दनाय नमः। पार्वतीपुत्राय नमः। अग्रगण्याय नमः। प्रथमपूजिताय नमः। सिद्धिबुद्धिसमेत महागणाधिपतिदेवताभ्यो नमो नमः। मल्लिकादीनसुगन्धिमालादिचारयप्रभो मया वृतानि पूजार्थान् पुष्पाणि प्रतिगृह्यताम्। पुष्पैः पूजयामि। नानाविधपरिमलपत्रिपुष्पाणि समर्पयामि। स्वाहा। ॐ समानाय स्वाहा। नैवेद्यं निवेदयामि मङ्गलनीराञ्जनदीपम्। मंगलमूर्ति दर्शन मात्रे माना शरणे मात्रे माना कामनापूर्ती जय देव जय देव। रत्नाखचिताहार तुझ गौरी कुमारा चंदनाची उभे कुंकुमेश्वरा जय देव जय देव जय मंगलमूर्ति दर्शन मात्रे माना शरणे मात्रे माना कामनापूर्ती जय देव जय देव। लंबोदर पीतांबर फणिवर वंदना सर्वसुंदर कुंड त्रिनयना दास रामाचा वाटपाहे सदना संकष्टी पावावे निर्वाणी रक्षावे सुरवर गजवदना जय देव जय मंगलमूर्ति हो श्री मंगलमूर्ति दर्शन मात्रे माना शरणे मात्रे माना कामनापूर्ती जय देव जय देव। कयोसगिति सर्पादिनाथहार वरद सर्वशंकर नमकंबुज चमकंबुनामज तुलचे चमकंबुमीद जलकमाक्षितमरिदलचुचुन्न करवीर मल्लिकार्जुनैन गन्धसुममुलन्न मुरिपम्मुतोड बिल्व पूजमुद्रसल्पुचुन्न चूडामणि कुटाक्तदुण्डशोणशरहर कोडोरिवास श्री महेश गोपति ध्वजा कर्पूर मंगलारति श्रीकंठयोसगिति सर्पादिनाथहार वरद सर्वशंकर कर्पूरगौरकरुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। दिव्या कर्पूरमङ्गलमहानीराञ्जनदीपं सन्दर्शयामि। नीराञ्जनान्तरेण शुद्धाचमनं समर्पयामि। शुद्धाचमनं समर्पयामि। रक्षां धारयामि। गणपति बप्पा नमः। रामदेवाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। रुद्राय नमः। कालाय नमः। बलविकरणाय नमः। बलविकरणाय नमः। बलाय नमः। बलप्रमदनाय नमः। सर्वभूत दमनाय नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मान् भावसुम्भवा त्राहि कृपया देवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्षो गणाधिपः। प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि। नमस्कारं करोमि। చెప్పండి। మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే। అనేన ఆచరిత మహాగణపతి దేవత పూజనేన భగవాన్ సర్వాత్మక సర్వం శ్రీ మహాగణపతి దేవత చరణార విద్యార్పణమస్తు। అపరాధం క్షమస్వం। గజానన భగవాన్ కీ జై।